अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। सर्वादौ प्रमुखाः वार्ताः। नेपालदेशे वृष्टेः अनन्तरं बिहारराज्ये अनेकेषु जनपदेषु जलौघः। कोसी जलबन्धे जलस्तरः सर्वाधिकः। उत्तरप्रदेशस्य कुशीनगरं समेत्य केषुचित् क्षेत्रेषु जलौघस्थितिः। नेपाले अद्यावधि 70+ जनानां मृत्युः। हरियाणा राज्ये राहुल गान्धीं समेत्य अनेकेषां नेतॄणाम् अद्य जनसभाः। नायब सैनिः राहुल गान्धिनम् आक्षिप्तवान्, उक्तवान् यत् हरियाणा पर्यटनात् पूर्वम् आरक्षणविषये उत्तरं दद्यात्। तत्रैव मायावती अद्यापि निर्वाचनप्रचारं कुर्यात्। फरीदाबादतः आम आदमी पार्टी इति दलस्य प्रत्याशी प्रवेश मेटलः भाजपादले प्रविष्टः। झारखंडे भाजपा परिवर्तन यात्रया राजनैतिकतापमानं वर्धितम्। अद्य योगी आदित्यनाथः, हिमंत बिस्वा शर्मा इत्येषः अथ अनेके नेतारः हेमंत सोरेन प्रशासनम् आलोचयेयुः। तिरुमला तिरुपति देवस्थानम् इत्यस्य मन्दिरस्य प्रसादमोदकेषु पशुमेधस्थितिम् आलक्ष्य प्रवर्तमाने प्रकरणे शीर्षन्यायालयः अद्य वादश्रवणं कुर्यात्। शीर्षन्यायालयस्य समक्षं विशेषान्वीक्षणदलपक्षतः अन्वीक्षणस्य अस्ति याचना। यमनदेशे हूती विद्रोहिषु इस्राएल देशीय आक्रमणात् परं नवः घटनाक्रमः। प्रधानमन्त्री नेतन्याहू इत्येतेन विपक्षी नेता अपि प्रशासने कृतः सम्मिलितः। अपरत्र बाइडेन इत्येतेन मध्यपूर्वैशिया क्षेत्रे युद्धात् मोचनार्थं दत्तः परामर्शः। वार्ताः विस्तृतीकृताः। नेपालदेशे अनारतं वृष्टिकारणात् भूस्खलनेन च शताधिकाः जनाः मृताः, अनेके च व्रणिताः सन्ति। वृष्टिकारणात् जलौघेन 300 गृहाणि 16 सेतवः क्षतिग्रस्ताः। नेपालस्य कार्यवाहकप्रधानमन्त्री प्रकाशमानसिंहः प्रशासनिकविभागाः आपत्प्रतीकाराय कार्याचरणाय निर्दिष्टवान्। देशे गतदिवसे वातावरणं किञ्चित् परिष्कृतं दृष्टिगतमासीत्। अतः त्रिभुवन अन्ताराष्ट्रीय विमानस्थानकेन सह देशस्य 8 विमानस्थानकेभ्यः विमानसेवाः प्रारब्धाः। अवधेयं यत् शुक्रवासरे शनिवासरे च वृष्टिकारणात् 400 उड्डयनसेवाः निरस्तीकृताः। तत्रैव स्थितौ चर्चार्थं प्रधानमन्त्री कार्यालयपक्षतः एकं सर्वदलीयोपवेशनमपि आकारितम्। नेपाले कतिपयदिवसेषु अतिवृष्टिकारणात् नदीषु जलस्तरः सङ्कटचिह्नम् अतिक्रामयति। नेपाले जलौघग्रस्तक्षेत्रेषु साहाय्योद्धारकार्यं प्रचल्यमानमस्ति। जम्मूकश्मीरे विधानसभा निर्वाचनस्य अन्तिमाय तृतीयाय च चरणाय मतदानार्थं सर्वप्रबन्धाः पूर्णाः सन्ति। प्रदेशे शान्तिपूर्णरीत्या सुचारुतया च मतदानं सुनिश्चेतुं व्यापकसुरक्षाव्यवस्था कृता अस्ति। एतस्मिन् चरणे श्वः 7 जनपदानां 40 विधानसभासनेषु मतदानम् आयोक्ष्यते। एतेषु आसनेषु 16 विधानसभासनानि कश्मीर संभागे अथ 24 आसनानि जम्मू संभागे विद्यन्ते। विधानसभा निर्वाचनस्य तृतीयचरणाय प्रचाराभियानं गतसायं तत्र अवसितम्। एतस्मिन् चरणे 18,सहस्राधिक-39 मतदातारः 15,400 प्रत्याशिनां भाग्यनिर्णयं करिष्यन्ति। मतदानं श्वः प्रातः 7 सायं 6 यावत् भविष्यति। ज्ञातमेव यत् जम्मूकश्मीरे विधानसभा निर्वाचनं 3 चरणेषु आयोज्यते। प्रथमे चरणे प्रतिशतं 61% मतदानम् अभवत्। द्वितीये च चरणे प्रतिशतं 58% मतदानम् अंकितमासीत्। मतगणना तु अक्टोबर मासस्य 8 दिनाङ्के हरियाणा राज्येन सह भविष्यति। हरियाणा राज्ये राहुल गान्धीं समेत्य अनेकेषां नेतॄणाम् अद्य जनसभाः भवेयुः। नायब सैनिः राहुल गान्धी इत्येतम् आक्षिप्तवान् अस्ति। असौ उक्तवान् यत् हरियाणा पर्यटनात् पूर्वम् आरक्षणविषये उत्तरम् असौ दद्यात्।
तत्रैव मायावती अद्यापि हरियाणाराज्ये निर्वाचनप्रचारं कुर्यात्। फरीदाबादतः आम आदमी पार्टी इति दलस्य प्रत्याशी प्रवेश मेटल इत्यसौ भाजपादले प्रविष्टः इत्यस्ति हरियाणाराज्यीयं निर्वाचनपरम् अद्यतनं वृत्तम्। प्रधानमंत्री नरेंद्र मोदी ह्यः मासिकस्य मन की बात इत्याख्यस्य कार्यक्रमस्य माध्यमेन देशवासिनः सम्बोधितवान्। मन की बात इत्येतस्य कार्यक्रमस्य 10-वर्षपूर्तिक्रमम् उद्दिश्य एतस्मिन् सन्दर्भे प्रधानमंत्री अवदत् यत् मन की बात इत्येतस्य कार्यक्रमस्य अस्यां सुदीर्घयात्रायां बहवः विशिष्टक्षणाः आगताः, येषां विस्मरणम् असौ कदापि न कर्तुं शक्नोति इति। एतेन वचनेन सह एव प्रधानमंत्री मोदी जनसञ्चारं माध्यमेभ्यः धन्यवादं प्रकटयन् अवदत् यत् तेषां निरन्तरप्रयत्नानां कारणात् मन की बात इत्येषः कार्यक्रमः महत्त्वपूर्णं चरणं प्राप्तवान् अस्ति इति। इस साल 3 अक्टूबर को जब मन की बात के 10 वर्ष पूरे होंगे तब नवरात्रि का पहला दिन होगा। मन की बात की इस लंबी यात्रा के कई ऐसे पड़ाव हैं जिन्हें मैं कभी भूल नहीं सकता। मैं आज दूरदर्शन, प्रसार भारती और ऑल इंडिया रेडियो से जुड़े सभी लोगों की भी सराहना करूंगा। मैं विभिन्न टीवी चैनल्स को, रीजनल टीवी चैनल्स का भी आभारी हूं। मन की बात के द्वारा हमने जिन मुद्दों को उठाया उन्हें लेकर कई मीडिया हाउसेस ने मुहिम भी चलाई। मैं प्रिंट मीडिया को भी धन्यवाद देता हूं कि उन्होंने इसे घर घर तक पहुंचाया। हरियाणा विधानसभा निर्वाचनानुगुणं जेजेपी एएसपी इत्येतया दलीय संयुत्या सिरसा जनपदे स्वघोषणापत्रं प्रकाशितम्। हरियाणा राज्यस्य पूर्व उपमुख्यमंत्री दुष्यंत चौटाला एएसपी इत्येतस्य दलस्य च अध्यक्षः चंद्रशेखर आजाद इत्यसौ च जनसेवापत्र इत्येतन्नाम्ना स्वकीयं घोषणापत्रं प्रकाशितमस्ति। एतस्मिन् पत्रे पूर्वसंयुतिसमन्विते प्रशासनावधौ जेजेपी इत्येतेन दलेन विहितानां विकासकार्याणामपि अत्र विशेषोल्लेखः कृतः अस्ति। अथ च घोषणापत्रे एतस्मिन् न्यूनतमसमर्थनमूल्ये शस्यानां क्रयणस्य, शस्यानां च प्रभूतहानिसन्दर्भे तु प्रतिप्रहलं 25,000 प्रदानपरा व्यवस्था अपि समुपकल्पिता अस्ति। जननायक शस्य सुरक्षा योजना मासिक्याः वृत्तिविरहितायाः 11,000 वृत्तेः अपि अत्र घोषणापत्रे प्रतिज्ञा कृता अस्ति। एवमेव अन्याः अपि बहव्यः लोकानुरञ्जिकाः योजनायाः अत्र ख्यापनम् अभवत्। भाजपा इत्येतस्य दलस्य नेता पूर्वराज्यपालः च तमिलिसाई सुंदरराजन इत्यसौ उदयनिधि स्टालिन इत्येतस्य तमिलनाडुराज्यस्य उपमुख्यमंत्री पदनिभालनानन्तरं तं लक्ष्यीकृतवान्। असौ अवदत् यत् उदयनिधेः उपमुख्यमन्त्रित्वेन उपस्थापनं वस्तुतः लोकतन्त्रस्य पृष्ठीकरणं, तमिलनाडुराज्ये वंशपरं शासनस्थापनमपि एव अस्ति। वस्तुतः लोकतन्त्रस्य प्रशासनस्य च कृते एतद् हितकरं नास्ति। उच्च न्यायालयस्य किशोरन्यायसमित्या दिव्यांगबालानाम् अधिकाराणां रक्षणम् अथ च अन्य सम्बद्धविषयेषु नवमः राष्ट्रीयवार्षिकपरामर्शकार्यक्रमः आयोजितः गतः। यूनिसेफ इंडिया इत्यस्य सहभागेन आयोजितस्य अस्य परामर्शकार्यक्रमस्य उद्देश्यं दिव्यांगबालानां कृते समावेशी समाज निर्माणार्थं जनेषु जागरूकतावर्धनमासीत्। कार्यक्रमे भारतस्य मुख्य न्यायाधीशः DY चन्द्रचूडः, केन्द्रीय महिला बाल विकास मंत्रिपदासीना अन्नपूर्णा देवी, उच्चतम न्यायालयस्य किशोरन्यायसमितेः अध्यक्षा न्यायमूर्तिः BV नागरत्ना सहैव यूनिसेफ इंडिया इत्यस्य प्रतिनिधिभूता सिन्थिया मैक्रेफे च भागं गृहीतवत्यौ। तिरुपति मंदिरस्य मोदकप्रसाद विषयके प्रकरणे विवादः वर्धमानः अस्ति। तावत् प्रकरणम् अन्वीक्षितुं विशेषान्वीक्षणदलं तिरुमाला तिरुपति देवस्थानम् इत्यस्य कार्यपालकाधिकारिणः J. श्यामला राव इत्येतस्य आवासं प्राप्नोत्।
अवधातव्यं यत् कतिपयदिनानां पूर्वमेव मोदकनिर्माणाय उपयुज्यमाने घृते पशुमेधस्थितिः अवलोकिता आसीत्। मुख्यमंत्री चंद्रबाबू नायडू इत्यसौ तावत् कथितवान् यत् जगन्मोहन रेड्डी प्रशासनस्य अवधौ एतत् प्रकारकस्य घृतस्य प्रयोगः कृतङ्गतः। एतस्य च पुष्टिः प्रयोगालय अन्वीक्षायामपि अभवत्। एतस्मिन्नेव प्रकरणे विविधपक्षान् ज्ञातुम् अथ अन्वीक्षणार्थं SIT इति विशेषान्वीक्षणदलं तिरुपति बालाजी मन्दिरं गत्वा निरीक्षणं कुर्वत् जनैः सह सम्भाषितवत्। तिरुमला तिरुपति देवस्थानम् इत्यस्य मन्दिरस्य प्रसादमोदकेषु पशुमेधस्थितिमालक्ष्य प्रवर्तमाने प्रकरणे शीर्षन्यायालयः अद्य वादश्रवणं कुर्यात्। एतस्मिन् प्रकरणे भाजपा इत्येतद्दलस्य नेता सुब्रह्मण्यं स्वामी अथ तिरुमला तिरुपति देवस्थानम् इत्यस्य न्यासस्य पूर्वाध्यक्षः राज्यसभा सांसदः च YV सुब्बा रेड्डी इत्यसौ याचिकां प्रविष्टवन्तौ। सुब्रह्मण्यं स्वामी इत्येषः स्वयाचिकायाम् आन्ध्रप्रदेशस्य मुख्यमन्त्रिणः चंद्रबाबू नायडू इत्येतद्वारा कृतानाम् आक्षेपाणां निरीक्षणाय पृष्टवान्। तत्रैव BY सुब्बा रेड्डी इत्येषः स्वयाचिकायां शीर्षन्यायालयस्य सेवानिवृत्तन्यायाधीशानाम् अधीने स्वतन्त्रान्वीक्षणसमितिं विरच्य आक्षेपाणाम् अन्वीक्षणाय पृष्टवान्। विदेशमंत्री डॉक्टर S जयशंकरः न्यूयॉर्क नगरे पैन IIT एलुमनाई फाउंडेशन इत्यस्य शुभारंभकार्यक्रमे भागं गृहीतवान्। विदेशमंत्री विकसित भारत निर्माणप्रयासेषु विदेशेषु निवसतः भारतीयसमुदायस्य योगदानस्य प्रशंसाम् अकरोत्। एतस्मिन् अवसरे डॉक्टर S जयशंकरः उन्नतप्रौद्योगिक्याः विनिर्माण पारिस्थितिकीतन्त्रस्य च विषये स्वविचारं सर्वैः सह संविभाजितवान्। कानपुरस्य ग्रीन पार्क क्रीडाङ्गणे भारत बांग्लादेशयोः मिथः क्रीड्यमाना क्रिकेट निकषस्पर्धा वृष्टिकारणेन निरस्ता। कानपुरनगरे प्रचण्डवृष्ट्या क्रीडाङ्गणं सिक्तं जातम्। एतस्मात् कारणात् तृतीयदिवसे अपि स्पर्धा न आरब्धा। ह्यः अपराह्ने 2 वादने क्रीडाङ्गणस्य निरीक्षणानन्तरं निर्णयोऽयं स्वीकृतः। एतस्यां स्पर्धायाम् अधुना यावत् केवलं 35 कन्दुकक्षेपचक्राणि एव क्रीडितानि। प्रथमदिवसे बांग्लादेशदलेन 35 कन्दुकक्षेपचक्रेषु 3 स्तोभहानिपुरस्सरं 7,100 धावनाङ्काः समर्जिताः आसन्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।